Namaste, devotees. Shobhana Yoga is a yoga that gives enormous wealth, and this yoga has come today, that is, on this Friday. So, I have chanted a very powerful Mother Goddess Lakshmi mantra told by Sarva Devas, that is, all gods. By listening to this powerful mantra today with devotion for 108 times each in the morning and evening, enormous financial profits will be obtained, problems related to debt will be removed, and life will be filled with happiness. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all options. Also comment as Om Shri Lakshmiye Namaha. परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्
परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं
सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्
परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं
सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम्
इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम् परमैश्वर्ययुक्तं च विद्यावन्तं यशस्विनम् इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्